श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः। पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिम्। नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः। कृपालुः पातु मे हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलढमरु शङ्खचक्रधरकरान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यत् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंस्रात् दुष्प्रयोगादितो घतः। आदिव्याधिभयोर्तिभ्यो दत्तात्रेय सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञान्तीञ्च पातु मे नित्यम् अनसूयानन्दवर्धनः। बालोन्मत्तपिशाच भोद्युनित्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। योऽपि तद्दत्तकवचं सन्नह्याद्भक्तिभावितः। सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यः देवैरप्यपराजितः। भुक्त्वा त्र्यदिव्यान् भोगान् स देहान्ते तत्पदं व्रजेत्। स देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः। पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिम्। नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः। कृपालुः पातु मे हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलढमरु शङ्खचक्रधरकरान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं। नानारूपधरोऽवतु। वर्जितं कवचेनान्यत् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंस्रात् दुष्प्रयोगादितो घतः। आदिव्याधिभयोर्तिभ्यो दत्तात्रेय सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञान्तीञ्च पातु मे नित्यम् अनसूयानन्दवर्धनः। बालोन्मत्तपिशाच भोद्युनित्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। योऽपि तद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यः देवैरप्यपराजितः भुक्त्वा त्र्यदिव्यान् भोगान् स देहान्ते तत्पदं व्रजेत्। स देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः। पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः। कृपालुः पातु मे हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलढमरु शङ्खचक्रधरकरान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यत् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंस्रात् दुष्प्रयोगादितो घतः। आदिव्याधिभयोर्तिभ्यो दत्तात्रेय सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञान्तीञ्च पातु मे नित्यम् अनसूयानन्दवर्धनः। बालोन्मत्तपिशाच भोद्युनित्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। योऽपि तद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यः देवैरप्यपराजितः भुक्त्वा त्र्यदिव्यान् भोगान् स देहान्ते तत्पदं व्रजेत्। स देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः। पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः। कृपालुः पातु मे हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलढमरु शङ्खचक्रधरकरान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यत् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंस्रात् दुष्प्रयोगादितो घतः। आदिव्याधिभयोर्तिभ्यो दत्तात्रेय सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञान्तीञ्च पातु मे नित्यम् अनसूयानन्दवर्धनः। बालोन्मत्तपिशाच भोद्युनित्सन्धिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। योऽपि तद्दत्तकवचं सन्नह्याद्भक्तिभावितः। सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यः देवैरप्यपराजितः। भुक्त्वा त्र्यदिव्यान् भोगान् स देहान्ते तत्पदं व्रजेत्। स देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः। पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः। कृपालुः पातु मे हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलढमरु शङ्खचक्रधरकरान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यत् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंस्रात् दुष्प्रयोगादितो घतः। आदिव्याधिभयोर्तिभ्यो दत्तात्रेय सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञान्तीञ्च पातु मे नित्यम् अनसूयानन्दवर्धनः। बालोन्मत्तपिशाच भोद्युनित्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। योऽपि तद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यः देवैरप्यपराजितः भुक्त्वात्र्यदिव्यान् भोगान् स देहान्ते तत्पदं व्रजेत्। स देहान्ते तत्पदं व्रजेत्। श्रीपादः पातु मे पादौ ऊरू सिद्धासनस्थितः। पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्स्रष्टा उदरं पातु दलोदरः। कृपालुः पातु मे हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलढमरु शङ्खचक्रधरकरान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यस्रवाः श्रुति। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यत् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंस्रात् दुष्प्रयोगादितो घतः। आदिव्याधिभयोर्तिभ्यो दत्तात्रेय सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञान्तीञ्च पातु मे नित्यम् अनसूयानन्दवर्धनः। बालोन्मत्तपिशाच भोद्युनित्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। योऽपि तद्दत्तकवचं सन्नह्याद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यः देवैरप्यपराजितः भुक्त्वात्र्यदिव्यान् भोगान् स देहान्ते तत्पदं व्रजेत्। स देहान्ते तत्पदं व्रजेत्। इति श्री दत्तात्रेयकवचं सम्पूर्णम्।